தேவாதிதேவாய நமக. ஓம் தைவத்யாய நமக. ஓம் தாம்ரோஷ்டாய நமக. ஓம் தாம்ரலோச்சனாய நமக. ஓம் பிங்களாட்சாய நமக. ஓம் பிஞ்சசூடாய நமக. ஓம் மணாமணி விபூஷிதாய நமக. ஓம் புஜங்கபூஷணாய நமக. ஓம் போகாய நமக. ஓம் போகானந்தகராய நமக. ஓம் அபயாய நமக. ஓம் பஞ்சகஸ்தேன சம்பூஜ்யாய நமக. ஓம் பஞ்சபாணேன சேவிதாய நமக. ஓம் பவாய நமக. ஓம் சர்வாய நமக. ஓம் பானுமயாய நமக. ஓம் பிரஜாபத்ய ஸ்வரூபகாய நமக. ஓம் ஸ்வச்சந்தாய நமக. சந்தசாஸ்திரஜாய நமக. ஓம் தாத்ராய நமக. ஓம் தேவமனுஷ பிரபவே நமக. ஓம் தசபுஜே நமக. ஓம் தனாதக்ஷாய நமக. ஓம் தானவானாம் விநாசனாய நமக. ஓம் சகசிராட்சாய நமக. சத நிஷ்பன்னாய நமக. ஓம் சதானந்தாய நமக. ஓம் சமாகமாய நமக. ஓம் கருடாத்ரிவாசாய நமக. ஓம் கம்பீராய நமக. ஓம் கந்தாத்ரிகாய நமக. ஓம் கணேஸ்வராய நமக. ஓம் கண்டகாவாசாய நமக. ஓம் கோமேதாய நமக. ஓம் கோகுலை பரிவாரிதாய நமக. ஓம் பரிவேஷாய நமக. ஓம் பாதஜானனே நமக. ஓம் பிரியங்கத்ரமவாசகாய நமக. ஓம் குகாவாசாய நமக. ஓம் குருவராய நமக. ஓம் வந்தனீயாய நமக. ஓம் பதான்யகாய நமக. ஓம் விருத்தாகாராய நமக. ஓம் வேணுபாணியே நமக. ஓம் வீணாதண்டதராய நமக. ஓம் ஹராய நமக. ஓம் ஐமில்யாய நமக. ஓம் ஹோத்ருதுபகாய நமக. ஓம் ஹௌத்ரக்யாய நமக. ஓம் போஜசாம்பதையே நமக. ஓம் பவமானாய நமக. ஓம் பிரஜாதந்து பிரதாய நமக. ஓம் தண்ட விநாசனாய நமக. ஓம் நிமீல்யாய நமக. ஓம் நிமிஷாத்தக்யாய நமக. நிமிஷாகார காரணாய நமக. ஓம் லிகுடாவாய நமக. ஓம் லிடாகாராய நமக. ஓம் லக்ஷ்மீவந்தியாய நமக. ஓம் வரப்பிரபவே நமக. ஓம் நிடாக்கியாய நமக. ஓம் மங்களாவாசாய நமக. ஓம் சுஷும்னா மத்தியசம்பவாய நமக. ஓம் பிக்ஷாடனாய நமः. ஓம் பீமவத்சதே நமः. ஓம் வரகீர்த்தயே நமः. ஓம் சவேஸ்வராய நமः. ஓம் வாசாதீதாய நமः. ஓம் வருணதியே நமः. ஓம் பரிவேத்தே நமः. ஓம் பிரமாணகாய நமः. ஓம் அப்பிரமேயாய நமः. ஓம் அனிருத்தாய நமः. ஓம் அனந்தாதித்ய சுப்பிரபாய நமः. ஓம் வேதப்பிரியாய நமः. ஓம் விஷக்கிராகாய நமः. ஓம் வரதான கரோத்தமாய நமः. ஓம் விபினாய நமः. ஓம் வேதசாராய நமः. ஓம் வேதாந்தே பரிதோஷிதாய நமः. ஓம் வக்ரகுமாய நமः. ஓம் வக்ரவாசே நமः. வரதாத்ரே நமः. விமானவதே நமः. வஜ்ரகாந்தாய நமः. வம்சவராய நமः. வடலட்சம் சாரதாய நமः. விப்ரக்ரீடாய நமः. விப்ரபூஜ்யாய நமः. வேதாராசிய நமः. ஜலாலகாய நமः. ஷோடஸ்யாய நமः. क्रोडनेत्राय नमः. கோலாகலாய நமः. கபாலபதே நமः. கஞ்சிபீடாய நமः. பஞ்சுபாததே நமः. கிரியமானாய நமः. கிரியாபிரதாய நமः. क्रीडानादाय நமः. नीलகஸ்தாய நமः. क्रोच्यमानाय नमः. வலாதிகாய நமः. கனகாய நமः. கோத்ருபாகினே நமः. ஓம் கவாதாய நமः. கஜராய நமः. ககாய நமः. கனகாய நமः. ஓம் குணநிர்துஷ்டாய நமः. ஓம் குணத்யாகினே நமः. ஓம் புஜாதிபாய நமः. ஓம் பாடலாய நமः. ஓம் பத்ரகாரிணே நமः. ஓம் பாலாசாய நமः. ஓம் புத்திரவர்த்தனாய நமः. பித்ருசச்சரிதாய நமः. ஓம் ரேக்தாய நமः. ஓம் பாபவஸ்வ புனசுஜே நமः. ஓம் பாலநேத்ராய நமः. ஓம் உத்தகேஷாய நமः. உல்லகல்காரூஷிதாய நமः. ஓம் பணிதேவியாய நமः. ஓம் பட்டபத்ராய நமः. ஓம் படவே நமः. ஓம் வாக்மினே நமः. ஓம் வயோதிகாய நமः. ஓம் சோரநாட்யாய நமः. சோரவேகாய நமः. சோரக்னாய நமः. கௌரிவர்தனாய நமः. கஞ்சலாட்சாய நமः. சாமரகாய நமः. ஓம் மரீஜயே நமः. ஓம் மந்தகாமிகாய நமः. ஓம் விடாபாய நமः. ஓம் மேகவாகாய நமः. ஓம் மைலின்யாய நமः. ஓம் மோதகாய நமः. ஓம் மனசே நமः. ஓம் அனுரூபாய நமः. ஓம் மந்திரதேவாய நமः. ஓம் மந்திரராஜே நமः. ஓம் மகாதிருடாய நமः. ஓம் சூபிச்சாய நமः. ஓம் நரதாத்ரே நமः. ஓம் தேவவந்தியாய நமः. ஓம் தாரணாய நமः. யஜ்ஞப்பிரியாய நமः. ஓம் யமாபியக்ஷாய நமः. ஓம் யுவக்ரீடாய நமः. ஓம் விவேகணாய நமः. ஓம் ததிப்பிரியாய நமः. ஓம் துராதட்டாய நமः. ஓம் தாருபாலனாய நமः. தனூஜக்னே நமः. ஓம் தாமோதராய நமः. தாமதராய நமः. ஓம் தட்சிணாமூர்த்தி ரூபகாய நமः. ஓம் சசீமூர்த்தியாய நமः. ஓம் சங்ககர்ணாய நமः. ஓம் சந்திரசூடாய நமः. ஓம் மனுப்பிரியாய நமः. ஓம் குடரூபாய நமः. ஓம் குடாகேஷாய நமः. ஓம் குலதர்மபராயணாய நமः. ஓம் காலகண்டாய நமः. ஓம் காடகாத்ராய நமः. ஓம் கோத்திரரூபாய நமः. ஓம் குலேஸ்வராய நமः. ஓம் ஆனந்த பைரவாராத்யாய நமः. ஓம் ஹயமீர பலப்பிரதாய நமः. ஓம் தத்யன்னாசக்தகிருதயாய நமः. ஓம் गुणान्नं प्रीतमानसाय नमः। ओं कृतान्तशक्तहृदयाय नमः। ओं गौराङ्गाय नमः। ओं कल्पपञ्चकाय नमः। ओं गणेशपूज्याय नमः। ओं गगनाय नमः। ओं गणानां पतये नमः। ओं गर्जिताय नमः। ओं चन्मयीनाय नमः। ओं शशिवरदाय नमः। ओं साधूनां पतये नमः। ओं आङ्कीरसे नमः। ओं चराचरमयाय नमः। ओं शान्ताय नमः। ओं दरवेशाय नमः। ओं सदाशवाय नमः। ओं वीराराध्याय नमः। ओं वक्रगमाय नमः। ओं वेदाङ्गाय नमः। ओं वेदसञ्चाराय नमः। ओं पर्वतारोहणाय नमः। ओं भूषणे नमः। ओं परमेशाय नमः। ओं प्रजापतये नमः। ओं भावज्ञाय नमः। ओं भवरोग्ने नमः। ओं भवसागरधारणाय नमः। ओं चिदग्निदेगाय नमः। ओं चिद्रूपाय नमः। ओं चिदानन्दाय नमः। ओं चिदाकृते नमः। ओं नाट्यक्रियाय नमः। ओं नरपतये नमः। ओं नरनारायणार्चिताय नमः। ओं निषादराजाय नमः। नीहाराय नमः। ओं नेष्ट्रे नमः। ओं निष्ठूरभाषणाय नमः। ओं निम्नप्रियाय नमः। ओं नीलनेत्राय नमः। ओं नीलाङ्गाय नमः। ओं नीलकेशाय नमः। ओं सिंहाक्षाय नमः। ओं सर्वविघ्नेशाय नमः। ओं सामवेदपरायणाय नमः। ओं धनगादिमुनिध्येयाय नमः। ओं सर्वरीशाय नमः। ओं गणाननाय नमः। ओं सुगुणाय नमः। ओं सुलभाय नमः। ओं स्वर्गाय नमः। ओं शशीनाथेन पूजिताय नमः। ओं गायिनाय नमः। ओं कामदहनाय नमः। ओं दग्धभावाय नमः। ओं धरादिवाय नमः। ओं धामग्रन्थिने नमः। ओं चतश्रीशाय नमः। ओं तन्त्रीफालाय नमः। ओं तारकाय नमः। ओं ताम्राक्ष्याय नमः। ओं तीक्ष्णदंष्ट्राय नमः। ओं तिलपूज्याय नमः। ओं तिलोदराय नमः। ओं माण्डूकर्णाय नमः। ओं मृडाधीशाय नमः। ओं मेरुवर्णाय नमः। ओं महोदराय नमः। ओं मार्ताण्डभैरवाराध्याय नमः। ओं मणिरूपाय नमः। ओं मरुत्वहाय नमः। ओं माशप्रियाय नमः। ओं मधुबालाय नमः। ओं मृणालाय नमः। ओं मोहिनीपदये नमः। महाकामेशनयनाय नमः। ओं माधवाय नमः। ओं मदकल्पिताय नमः। ओं मूलाधाराम्बुजावासाय नमः। ओं मूलविद्यास्वरूपकाय नमः। ओं स्वाधिष्ठानामयाय नमः। ओं स्वस्थाय नमः। ओं स्वस्तिवाक्याय नमः। ओं शिवायुधाय नमः। ओं मणिपूराब्जनिलयाय नमः। ओं महाभैरवपूजिताय नमः। ओं अनागताब्जरसिकाय नमः। ओं श्रीङ्काररजपेशलाय नमः। ओं भ्रूमध्यवासाय नमः। ओं भ्रूकान्ताय नमः। ओं भरद्वाजप्रमोदिताय नमः। ओं सहस्राराम्बुजावासाय नमः। ओं सवित्रे नमः। ओं रामवाचकाय नमः। ओं मुकुन्दाय नमः। ओं गुणातीताय नमः। ओं गुणपूज्याय नमः। ओं गुणाश्रयाय नमः। ओं धन्याय नमः। ओं धनमृते नमः। ओं दाहाय नमः। ओं धनदानकराम्बुजाय नमः। ओं महाजयाय नमः। महादीनाय नमः। ओं मायाहीनाय नमः। ओं मनस्याय नमः। ओं माटनाय नमः। ओं मोक्षवरदाय नमः। ओं मत्वयी गुणराजनाय नमः। ओं मङ्गलाय नमः। ओं बिन्दुजूडाय नमः। ओं विद्याभवतृगाय नमः। ओं पायसायप्रियाय नमः। पर्वपक्षमासविभाजकाय नमः। वज्रभूषाय नमः। ओं वज्रकायाय नमः। ओं विरिञ्जाय नमः। ओं वरभक्षणाय नमः। ओं विज्ञानकलिकासन्दाय नमः। विश्वरूपप्रदर्शनाय नमः। ओं डम्बग्नाय नमः। ओं तपगोषग्नाय नमः। ओं नागमालाय नमः। ओं तपोजिताय नमः। ओं द्रोणकुम्भाविहिताय नमः। रोहिनाशाय नमः। ओं तपादुराय नमः। ओं महादीनेन्द्रवरदाय नमः। महासंसारनाशनाय नमः। ओं वागिनी हागिनी भक्ताय नमः। ओं लवणामोदिधारणाय नमः। ओं काकिलाय नमः। ओं कालवाचग्नाय नमः। ओं कर्मबन्धविमोचकाय नमः। ओं मोचकाय नमः। ओं मोहनभिन्नाय नमः। ओं भगाराध्याय नमः। ओं बृहद्गणवे नमः। ओं अक्षयाय नमः। ओं अक्रूरवरदाय नमः। ओं अग्रागमविनाशनाय नमः। ओं डागिनाय नमः। ओं सूर्यदेश्वरे नमः। ओं सर्वपुरुषाय नमः। ओं सद्गुरुवे नमः। ओं स्वतन्त्राय नमः। सर्वतन्त्रेशाय नमः। ओं दक्षिणाभिषेश्वराय नमः। ओं सच्चिदानन्दकलिकाय नमः। ओं प्रेमरूपाय नमः। ओं प्रियङ्कराय नमः। ओं विद्या जगदधिष्ठानाय नमः। ओं मुक्तिदाय नमः। ओं मुक्तिरूपकाय नमः। ओं मुमुक्षवे नमः। ओं कर्मबलदाय नमः। ओं मार्गदर्शकाय नमः। ओं कर्मणाय नमः। ओं महाबुद्धाय नमः। ओं महाशुद्धाय नमः। ओं सुवर्णाय नमः। ओं सुखप्रियाय नमः। ओं सोमप्रियाय नमः। ओं शिरप्रीताय नमः। पर्वराराधनतत्पराय नमः। ओं अजवाय नमः। ओं जनहंसाय नमः। ओं अनवाणी प्रबोधिताय नमः। ओं अर्चिताय नमः। ओं वर्धनाय नमः। ओं वाग्विडे। विद्युत्प्रियाय नमः। ओम लासिप्रियाय नमः। लयकराय नमः। ओम लाभालाभविवर्धिताय नमः। ओम पञ्चाननाय नमः। पञ्चमुण्डाय नमः। ओम पञ्चयज्ञफलप्रदाय नमः। ताय नमः। पापिकेशाय नमः। पर्जन्यसमगर्जनाय नमः। ओम पापार्ये नमः। ओम परमोधाराय नमः। ओम प्रजेशाय नमः। पञ्चनाशनाय नमः। ओम नष्टकर्मणे नमः। ओम नष्टवेदाय नमः। ओम इष्टसिद्धिप्रदायकाय नमः। ओम नागाधीशाय नमः। ओम नष्टपापाय नमः। ओम इष्टनामविदायकाय नमः। ओम तामरस्याय नमः। ओम अप्रमेयाय नमः। ओम भाषण्डिने नमः। ओम पर्वतप्रियाय नमः। ओम पञ्चकृत्याय नमः। ओम पञ्चपञ्चादिशायिकाय नमः। ओम परोभेदाय नमः। ओम पद्माक्षाय नमः। ओम पद्मवदनाय नमः। ओम भावगाभाय नमः। ओम प्रियङ्कराय नमः। ओम कार्तस्वराङ्गाय नमः। ओम गौराङ्गाय नमः। ओम गौरीपुत्राय नमः। ओम गणेश्वराय नमः। ओम आश्लिष्टाय नमः। ओम क्लिष्टवपुषे नमः। ओम श्रीधांसवे नमः। ओम सुभादीते नमः। ओम दक्षध्वंसाय नमः। ओम दक्षकराय नमः। ओम भराय नमः। ओम कात्यायिनी सुधाय नमः। ओम सुमुखाय नमः। ओम मार्गणाय नमः। ओम गर्भाय नमः। ओम गर्भभङ्गकाय नमः। ओम कुशासनाय नमः। ओम कुलबालपतये नमः। ओम श्रेष्ठाय नमः। ओम भवमानाय नमः। ओम प्रजाधिपाय नमः। ओम दक्षप्रियाय नमः। ओम दर्वीकराय नमः। ओम दीर्घकायकाय नमः। ओम दिवाकराय नमः। ओम वेरीनाथप्रियाय नमः। ओम बृन्दाय नमः। ओम बृहत्सेनाय नमः। ओम सुबालकाय नमः। ओम सुब्रह्मणाय नमः। ओम ब्रह्मरसिकाय नमः। ओम रसज्ञाय नमः। ओम लजधात्रिवासे नमः। ओम दिविरत्नाय नमः। ओम मिहिरपाय नमः। ओम महानीलसमप्रभाय नमः। ओम श्री चन्दनविलिप्ताङ्गाय नमः। ओम श्रीपुत्राय नमः। ओम धनुप्रियाय नमः। ओम लाक्षावर्णाय नमः। ओम लसत्कर्णाय नमः। ओम रजनिध्वंसिसन्निभाय नमः। ओम बिन्दुप्रियाय नमः। ओम अम्बिकापुत्राय नमः। ओम भैन्दवाय नमः। ओम बलनायकाय नमः। ओम आभरणधारकाय नमः। ओम दत्ताय नमः। दत्तकृष्णफलप्रदाय नमः। ओम भरत्प्रदाय नमः। ओम महागर्वाय नमः। ओम चिरावासाय नमः। ओम सुखिप्रियाय नमः। ओम आयुष्मते नमः। ओम अनघाय नमः। ओम दूधाय नमः। ओम आयुर्वेदपरायणाय नमः। ओम हंसाय नमः। ओम परमहंसाय नमः। ओम अवधूताश्रमप्रियाय नमः। ओम अश्ववेगाय नमः। ओम अश्वहृदयाय नमः। ओम हयधैर्यबलप्रदाय नमः। ओम सुमुखाय नमः। ओम दुर्मुखाय नमः। ओम विघ्नाय नमः। ओम अविघ्नाय नमः। ओम विघ्नविनाशनाय नमः। ओम आर्याय नमः। ओम नाथाय नमः। ओम अर्यमाभासाय नमः। ओम बल्गुणाय नमः। ओम पार्वतीप्रियाय नमः। ओम पराविघ्नाय नमः। ओम घनग्रीवाय नमः। ओम ग्रीष्मसूर्यसमप्रभाय नमः। ओम किरीटिने नमः। कल्पशास्त्रज्ञाय नमः। ओम कल्पानलविधायकाय नमः। ओम ज्ञानविज्ञानफलदाय नमः। ओम विरिञ्जालि विनाशनाय नमः। ओम वीरमार्ताण्डवरादाय नमः। ओम वीरबाहुवे नमः। ओम पूर्वजाय नमः। ओम वीरसिंहासनाय नमः। ओम विद्याय नमः। वीरकार्याय नमः। आसदानवाय नमः। नरवीरसुहृत्सात्रे नमः। ओम नागरत्नभूषिताय नमः। वाचस्पतये नमः। ओम पुराणाय नमः। ओम स्ताय नमः। ओम समरेश्वराय नमः। ओम उर्वाग्रे नमः। ओम उमापुत्राय नमः। ओम उडरोगसुरक्षकाय नमः। ओम सिंगारसम्पूर्णाय नमः। ओम सिन्दूरतिलकाङ्किताय नमः। ओम कुङ्कुमाङ्गित सर्वाङ्गाय नमः। ओम कालकेनाशनाय नमः। ओम पद्मनाभप्रियाय नमः। ओम नेत्रे नमः। ओम नागगन्धर्वपूजिताय नमः। ओम सुषुम्नबोधनाय नमः। ओम गौराय नमः। ओम गौरी सुषुम्ननाशनाय नमः। ओम चिन्तानानि परिध्वंसिने नमः। चिन्तामणिविभूषिताय नमः। ओम जलाजल जगत्सृष्टे नमः। ओम शरत्कुण्डलगदये नमः। ओम उग्रास्याय नमः। ओम मूलनिधये नमः। ओम निधित्ये निषेविताय नमः। ओम नीराजनपवितमनसे नमः। ओम नीलनेत्राय नमः। ओम नयप्रदाय नमः। ओम केदाय नमः। ओम किराताय नमः। ओम कालात्मने नमः। ओम कल्पविग्रहाय नमः। ओम कल्पान्तभैरव आराध्याय नमः। ओम नागभद्रधराय नमः। ओम कलाघाटस्वरूपाय नमः। ओम रुद्रवराजमाधवे नमः। ओम दिनेशमण्डलावासाय नमः। ओम वासवेन प्रपूजिताय नमः। बबुलस्तम्भकर्मज्ञाय नमः। ओम पञ्चाशत्वर्णरूपकाय नमः। ओम चिन्ताहीनाय नमः। ओम चिदाक्रान्ताय नमः। ओम चारुबालाय नमः। ओम बलायुधाय नमः। ओम बन्धुकुसुमप्रज्ञाय नमः। ओम परकर्मवञ्चनाय नमः। चित्रकर्मदाय नमः, सङ्गीतलोलुपमनसे नमः। नित्यगम्भीरगर्जिताय नमः, गङ्गात्राय नमः, तत्त्वदाय नमः, अप्रभाय नमः, प्रेमलक्षणाय नमः, ओं लीलागमनहस्ताभ्याय नमः, बालद्वन्द्वभूषिताय नमः, गौरोत्रप्रथमचित्रावाय नमः, शिरीषकुसुमप्रियाय नमः, त्राणत्राणकराय नमः, ओं तस्मै नमः, ओं तत्त्वाय नमः, ओं तत्त्ववाक्यार्थबोधकाय नमः, ओं वर्गीयसे नमः, ओं विदुत्ताय नमः, ओं वेदान्तप्रतिपादकाय नमः, ओं मूलभूताय नमः, ओं मूलतत्त्वाय नमः, मूलाकारणविग्रहाय नमः, ओं आदिनाथाय नमः, ओं अक्षरदाय नमः, ओं वाणिजन्मने नमः, ओं अपराजिताय नमः, ओं गानप्रियाय नमः, ओं गानगौराय नमः, ओं महेशाय नमः, ओं विश्वमानसाय नमः, ओं गिरिजा सन्यरसिकाय नमः, ओं गिरिराजवर्तिताय नमः, ओं गिरिगुणकुम्भहस्ताभ्याय नमः, ओं पाशत्यागाय नमः, ओं चिरन्दनाय नमः, ओं सुधानाथसहस्राभ्याय नमः, सुरद्रुमबलेप्सिताय नमः, ओं रत्नकानकभूषाङ्गाय नमः, रावणादिप्रपूजिताय नमः, ओं गणकालेशप्रियाय नमः, ओं गञ्जगौरविनाशनाय नमः, ओं अशेषमोहाय नमः, ओं आयुर्विद्या वरप्रदाय नमः, अवपद्धतूलाङ्गाय नमः, ओं हारालङ्कृतकन्दराय नमः, ओं केतकी कुसुमप्रियाय नमः, ओं कळवै परिवारिताय नमः, ओं केकाप्रियाय नमः, ओं कार्तिकेयाय नमः, ओं कालङ्कनिन्द्रप्रियाय नमः, ओं जातकालाभसन्तुष्टाय नमः, ॐ समरे मृगसेविताय नमः, ॐ आम्रकूडाद्रिसञ्चाराय नमः, ॐ आम्नाय फलदायकाय नमः, ॐ अक्षसूत्रधृतपाणिये नमः, ॐ अक्षिरोगविनाशनाय नमः, ॐ मुकुन्दपूज्याय नमः, ॐ मोघाङ्गाय नमः, ॐ मुनिमानसदोषिताय नमः, ॐ तैलाभिषिक्तसुशिरसे नमः, ॐ तर्जनीमुद्रदर्शनाय नमः, ॐ तडागकामनप्रीताय नमः, ॐ तमोगणविनाशनाय नमः, ॐ अनामयाय नमः, ॐ अनादर्शाय नमः, ॐ अर्जुनाभाय नमः, ॐ मुदप्रियाय नमः, ॐ षाट्पुण्यपरिसम्पूर्णाय नमः, ॐ सप्तास्वादिगृहैस्तुताय नमः, ॐ वीरशोकाय नमः, ॐ प्रसादज्ञाय नमः, ॐ सप्तप्राणवरप्रदाय नमः, ॐ सप्ताशिषे नमः, ॐ त्रिनयनाय नमः, ॐ त्रिवेणीफलदायकाय नमः, ॐ कृष्णवर्मणे नमः, ॐ वेदमुखाय नमः, ॐ धारमण्डलमध्यगाय नमः, ॐ वीरणोपरपादाब्जाय नमः, ॐ वीरकङ्कणपाणिपदे नमः, ॐ विश्वमूर्तये नमः, ॐ शुद्धमुखाय नमः, ॐ शुद्धभस्मानुलेपनाय नमः, ॐ सुब्बध्वंसनी सम्पूज्याय नमः, ॐ रक्तकम्बकुलान्तकाय नमः, ॐ निषादादिस्वरप्रीताय नमः, ॐ नमस्कारफलप्रदाय नमः, ॐ भक्तारि पञ्चदादायिने नमः, ॐ सज्जीकृतसरायुधाय नमः, ॐ अभयङ्करमन्त्रज्ञाय नमः, ॐ कुब्जिकामन्त्रविग्रहाय नमः, ॐ धूम्रास्त्राय नमः, ॐ उग्रतेजस्विने नमः, ॐ दशकण्ठविनाशनाय नमः, ॐ आशुभागितहस्ताब्जाय नमः, गदायुधकराम्बुजाय नमः, ॐ पाशायुधसुपाणिये नमः, ॐ कपालायुधसद्भुजाय नमः, ॐ सहस्रमूर्तवदनाय नमः, ॐ सहस्रदिव्यलोचनाय नमः, ॐ नानाखेदिधनुष्पाणये नमः, ॐ नानास्तिभूषणप्रियाय नमः, ॐ आश्यामकोमलतनवे नमः, ॐ पुण्डरीकबलप्रदाय नमः, ॐ आरब्धाभाङ्गलोचनाय नमः, ॐ द्वादशाभृतप्रीताय नमः, ॐ आन्दोर्यामकृतमयाय नमः, ॐ शयनादिफलप्रियाय नमः, ॐ पशुबन्धफलदात्रे नमः, ॐ वाजपेयात्मदैवताय नमः, ॐ आब्रह्मकीटजनावनात्मने नमः, ॐ चम्पकप्रियाय नमः, ॐ पशुपादविभागज्ञाय नमः, ॐ पतिज्ञानप्रदायकाय नमः, ॐ कल्पेश्वराय नमः, ॐ कल्पवर्याय नमः, ॐ जातवेदप्रभाकराय नमः, ॐ कुम्भेश्वराय नमः, ॐ कुङ्कुमाणये नमः, वातललाडकाय नमः, ॐ दलिद्रमन्त्रसङ्काशाय नमः, ॐ सिंहवक्त्रप्रमर्दनाय नमः, ॐ कोकिलध्वनिदाकर्णिने नमः, ॐ कालनादुरतत्पराय नमः, ॐ नैयायिकमदन्नाय नमः, ॐ बौद्धशङ्कविनाशनाय नमः, ॐ हेमाब्जादृतपाणये नमः, ॐ होमसन्तुष्टमानसाय नमः, ॐ पितृयज्ञस्य फलदाय नमः, ॐ पितेगजनरक्षकाय नमः, ॐ पदादिकर्मनिरताय नमः, ॐ पृषुधाक्षप्रदायकाय नमः, महासुरवधोद्युक्ताय नमः, ॐ सहस्रप्रत्यक्षभक्षकाय नमः, ॐ महावर्षनिरोधनाय नमः, ॐ नागाधृतकराम्बुजाय नमः, ॐ नमः स्वागावषट् पल्लवप्रतिपादकाय नमः, ॐ मिगिरसुन्दृतखण्डाय नमः,। ஓம் மிகிரசத்ரகந்தாய நமக. ஓம் தந்திரீவாதன சங்கராய நமக. ஓம் சங்கீத பிரியமானதாய நமக. ஓம் ஜிதம் முகராவாசாய நமக. ஓம் மணிகூடாந்திரி சஞ்சாராய நமக. ஓம் லீலா சஞ்சாரதனகாய நமக. ஓம் லிங்கசாஸ்திர பிரவர்த்தகாய நமக. ஓம் ராகேந்திர சம்பன்னாய நமக. ஓம் யாக கர்ம பலப்பிரதாய நமக. ஓம் மைனாககிரி சஞ்சாராய நமக. ஓம் மதுவம்ச விநாசனாய நமக. ஓம் தாளகண்டபுராவாசாய நமக. ஓம் தமாலனபதேயசே நமக. ஓம் பவஸ்ய தேவஸ்ய சுதாய நமக. ஓம் சர்வஸ்ய தேவஸ்ய சுதாய நமக. ஓம் ஈசானஸ்ய தேவ சுதாய நமக. ஓம் பசுபதே தேவஸ்ய சுதாய நமக. ஓம் உக்ரஸ்ய தேவஸ்ய சுதாய நமக. ஓம் ரீத்ய தேவஸ்ய சுதாய நமக. ஓம் பீமஸ்ய தேவஸ்ய சுதாய நமக. ஓம் மகதோ தேவஸ்ய சுதாய நமக. ஓம் ஸ்ரீ பூர்ணா புஷ்கலாம்பா சமேத ஹரிஹரபுத்திர சுவாமின் நானாவித பரிமள புஷ்பாணி லக்ஷார்ச்சனாம் சமர்ப்பயாமி. சுவாமியே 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 சரணமையப்பா. ஸ்தோத்திரம். ஓம் மகாசாஸ்திரே நமக. ஓம் மகாதேவாய நமக. ஓம் மகாதேவசுதாய நமக. ஓம் அவ்யயாய நமக. ஓம் லோககர்த்ரே நமக. ஓம் லோகபத்ரே நமக. ஓம் லோககர்த்ரே நமக. ஓம் பராத்பராய நமக. ஓம் திரிலோகரட்சகாய நமக. ஓம் தன்வினே நமக. ஓம் தபஸ்வினே நமக. ஓம் பூதசைனிகாய நமக. ஓம் மந்திரவேதினே நமக. ஓம் மாருதாய நமக. ஓம் மகாவேதினே நமக. ஓம் ஜெகதீஸ்வராய நமக. ஓம் லோகாதிக்ஷாய நமக. ஓம் அக்ரண்யே நமக. ஓம் ஸ்ரீமதே நமக. ஓம் அப்ரமேய பராக்கிரமாய நமக. ஓம் சிம்ஹாரூடாய நமக. ஓம் கஜாரூடாய நமக. ஓம் அயாரூடாய நமக. ஓம் மகேஸ்வராய நமக. ஓம் நானாசத்ரதாய நமக. ஓம் அனர்காய நமக. ஓம் நானா வித்யா விசாரதாய நமக. ஓம் நானா ரூபதராய நமக. ஓம் வீராய நமக. ஓம் நானா பிராணி நிவேசகாய நமக. ஓம் மோதேஷாய நமக. ஓம் மோதிதாய நமக. ஓம் பிருத்யாய நமக. ஓம் புஜங்கபரணோத்தமாய நமக. ஓம் இக்ஷதர்மினே நமக. ஓம் புஷ்பபாணாய நமக. ஓம் ஓம் மாயாதேவி சுதாய நமக. மான்யாய நமக. ஓம் மகாநீதாய நமக. மகாகுணாய நமக. மகாதெய்வாய நமக. மகாருத்ராய நமக. ஓம் வைஷ்ணவாய நமக. ஓம் விஷ்ணுபூஜகாய நமக. ஓம் விக்னேஷாய நமக. வீரபத்ரேஷாய நமக. ஓம் பைரவாய நமக. ஓம் ஷண்முக துருவாய நமக. ஓம் மேருஷ்ருங்க சமாதீனாய நமக. ஓம் முனிசங்க நிஷேவிதாய நமக. ஓம் தேவாய நமக. வஜ்ராய நமக. ஜெகநாதாய நமக. கணநாதாய நமக. கணேஸ்வராய நமக. மகாயோகினே நமக. மகாமாயினே நமக. மகாத்யானினே நமக. மகாஸ்திராய நமக. ஓம் தேவசாஸ்திரே நமக. ஓம் பூதசாஸ்திரே நமக. ஓம் பீமநாத பராக்கிரமாய நமக. ஓம் நாகஹாராய நமக. ஓம் நாககேசாய நமக. ஓம் வ்யோமகேசாய நமக. ஓம் சனாதனாய நமக. ஓம் சுகுணாய நமக. ஓம் நிர்குணாய நமக. ஓம் நித்யாய நமக. ஓம் நித்யதிருப்தாய நமக. ஓம் நிராஸ்ரயாய நமக. ஓம் லோகாஸ்ரயாய நமக. ஓம் கருணாதீசாய நமக. ஓம் சதுஷ்டி கலாமயாய நமக. ஓம் ரிக்யஜுர் சாம அதர்வரூபிணி நமக. ஓம் மல்லகாசுர பஞ்சனாய நமக. ஓம் திரிமூர்த்தி நமக. ஓம் தைத்யமதனாய நமக. ஓம் பிரகிருதி நமக. ஓம் புருஷோத்தமாய நமக. ஓம் காலக்யாரணே நமக. ஓம் ராமாய நமக. ராமதாய நமக. ஓம் கமலேக்ஷனாய நமக. ஓம் கல்பவృక్షாய நமக. ஓம் மகாவிருட்சாய நமக. ஓம் வித்யாவிருட்சாய நமக. ஓம் விபூதிதாய நமக. ஓம் சம்சார தாப விச்சேத்ரே நமக. ஓம் பசுலோக பயங்கராய நமக. ஓம் ரோககத்ரே நமக. ஓம் பிராணதாத்ரே நமக. ஓம் பரகர விபஞ்சனாய நமக. சர்வசாஸ்திராந்த சத்யாய நமக. ஓம் நீதிமதே நமக. ஓம் பாவமஞ்சனாய நமக. ஓம் புஷ்கலா புண்ணா சம்யுக்தாய நமக. ஓம் பரமாத்மனே நமக. ஓம் சதாங்கரே நமக. ஓம் அனந்தாதித்ய நமக. ஓம் சுப்பிரமணியாய நமக. ஓம் மல்லினே நமக. ஓம் பக்தாய நமக. தேவேசாய நமக. பகவதே நமக. ஓம் பக்தவத்சலாய நமக. ஸ்ரீ பூர்ணா புஷ்கலாம்பா சமேத ஸ்ரீ ஹரிஹர சுவாமினே நமக. நானாவித பரிமள புஷ்பாணி அஷ்டோத்திர நாமாவளி. சரணமையப்பா. त्रिलोक्य चतुर्थं गृहाण मङ्गलं தெய்வம் திரைலோக்கியம் மங்களாவரம் புண்ணாமுஷ்பாமதனந்த சுவாமியே நமக. தீபம் தர்ஷயாமி தூபதீபானந்தரம் ஆசமனீயம் சமர்ப்பயாமி. அந்த பக்கம் மேட் இருக்கு, அதனால வைக்க முடியும். கற்பூரம் கற்பூரம் वेदागमेदं पुरुषं मकान्तम् आदित्यवर्णं तमदस्तु भाले सर्वाणि रूपाणि विजित्य धीरः तानानि वां समो वा एतस्य राज्यमानस्य यो राजासन् राजो वासो मे निगजसे देवसभा मेधानि कवेमन्ति भवन्ति एतागुं दो वै देवानागुं सभाः तयेवास्मै दवां प्रयच्छन्ति तयेन पुनस्तुवन्ते राज्याय देवसो राज्या भवति. पूर्णापुष्कलाम्बा समेत हरिगुरुमूर्ति स्वामी नमः. समस्त पापक्षयार्थं समस्त दुर्दोषान्तर्थं समस्त अपराध क्षमापणार्थं कर्पूरमङ्गलनीराजनं सन्दर्शयामि. नीराजनानन्तरमाचमनीयं समर्पयामि. समस्त राजोपचारं षोडशोपचारं समर्पयामि. हरिः ओम्. पुष्पं மந்திரபுஷ்பம் புஷ்பம் போடுங்க, புஷ்பம் போடுங்க. ஜபா புஷ்பம் வேத புஷ்பவான் பிரஜாவான் பசுமான் பவதி சந்திரவாமா வாம் புஷ்பம் புஷ்பவான் பிரஜாவான் பசுமான் பவதி ஏவம் வேத யோபாமாயதனம் வேத ஆயதனவான் பவதி. பூர்ணாபுஷ்கலாம்பாசமித ஹரிவிஷ்ணு சுவாமி நமக. வேதோக்தர மந்திர புஷ்பாஞ்சலிம் சமர்ப்பயாமி. ஜாதி ஜபக பன்னாக மல்லிகா உகலாதிபிः புஷ்பாஞ்சலிம் பிரதாஸ்யாமி. गृहाण पुरिधारणः पुष्पाञ्जलिं समर्पयामि. यानि कानि च पापानि जन्मान्तकृतानि च तानि तानि विनश्यन्ति प्रदक्षिणे पदे प्रकृष्टपापनाशाय प्रकृष्टफलसिद्धये प्रदक्षिणं करोमि च प्रसीद पुरुषोत्तमः भूतनाथ सदानन्द सर्वभूतदयापरा रक्ष रक्ष महाभागो शास्त्रे तुभ्यं नमो नमः. पूर्णापुष्कलाम्बा समेत हरिकृष्ण स्वामिने नमः. अनेक कोटि अनंत कोटि प्रदक्षिण नमस्कारान् समर्पयामि. छत्रं समर्पयामि, चामरं वीजयामि, व्यजनं समर्पयामि, गीतं श्रावयामि, वाद्यं श्रावयामि, नृत्यं दर्शयामि, आन्दोलिकां समर्पयामि, समस्त राजोपचार देवोपचारान् समर्पयामि. स्वस्ति प्रजाभ्य परिपालयन्तां न्यायेन वाक्येन महीं महीषाः. ॐ ब्राह्मणेभ्यो सुखमन्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु. कायेन वाचा मनसेन्द्रियैर्वा क्रियामनावान् हृदये स्वभावात् करोमि यद्यत् सकलं परस्मै श्रीमन्नारायणाय समर्पयामि. साम्ब सदाशिवायेति समर्पयामि. Swamiye, we thank the temple trustees and authorities for having given us this opportunity to conduct Laksharchana, and that was a very short notice. Many of you have come. Swamiye Sharanamayappa, Mr. Pradeep will want to say a vote of thanks. Swami Sharanam. Swami Sharanayyappa. സ്വാമി ശരണം. ശ്രീ കണ്ണൻ സ്വാമിയും സംഘവും ചേർന്ന് ഇന്നത്തെ ഈ പരിപാടി വളരെ ഭംഗിയായി നടത്തി തന്നു. അദ്ദേഹത്തിനോടും അദ്ദേഹത്തിൻ്റെ കൂടെ വന്ന എല്ലാ ഭക്തജനങ്ങളോടും നന്ദി പറയുവാൻ ഈ അവസരം ഞാൻ ഉപയോഗിക്കുകയാണ്. സ്വാമിയെ ശരണമയ്യപ്പ. கடைசி எல்லாரும் ஒரு கூட்டு சரணம் எல்லாரும் தைரியத்தை சொல்லுங்க. அறிந்தும் அறியாமலும் தெரிந்தும் தெரியாமலும் செய்த சகல குற்றங்களையும் மன்னித்து காத்து புறத்து நட்சத்திரமாற வேண்டி சத்தியமாய 18ஆம் படி மேல் வாழும் விழாள் வீரன் வீரமணிகண்டன் காசிராமேஸ்வரம் பாணி வியாழமணிக்கையாளம் ஓம் ஸ்ரீ பூர்ணா புஷ்கலாம்பா சமேத ஹரிகர சுதன் மோகினி சுதன் ஆனந்த சத்தனையனையப்ப சுவாமியே. ಫ್ರಂಟ್ ತೊಗೊಂಡೋಗಿ ಇಲ್ಲಿ ಅಲ್ಲಿ ಹೋಗ್ಬಿಟ್ಟು ಅಲ್ಲಿ ಮುಂದೆ ಹೋಗ್ಬಿಟ್ಟು ಇದ್ರ ಮೇಲೆ ಹಾಕ್ಬೇಡಿ, ದೀಪದ ಮೇಲೆ ಅವನು ಅನೌನ್ಸ್. ஏகாதசி ஆனதுனால கஞ்சி ஏற்பாடு பண்ணியிருக்கா. யாருக்கெல்லாம் கஞ்சி வேணுமோ கஞ்சி இருக்கு. பாக்கி உள்ளவர்களுக்கெல்லாம் ஆகாரம் ஏற்பாடு பண்ணியிருக்காங்க. அது மாதிரி தனியாக குரூப்லாம் கிடையாது. அவர் கூப்பிட்டா உடனே வந்துருவாங்க. அதல்ல இது எடுக்கல எங்க நடக்குது. ஆனா 100 பேருக்கு கிட்ட இருக்காங்க. ఇది ఎవ్రీ ఇయర్ ఉంటుంది. ఎవ్రీ ఇయర్ అఖండనామాలు చెప్తున్నాను. അദ്ദേഹം స్వామి അദ്ദേഹം ಅಖಂಡನಾಮ కొంచెం కొంచెం ಇಲ್ಲ ಸರ್, ಇದೆ ಗೋಧುಂಬೆ ಗಂಜಿಗೆ ಇಪ್ಲ ಕೊಡ್ತೀವಿ ಇಲ್ಲ ಗೋಧುಂಬೆ ಗಂಜಿ ನೋಡುವವರೆಗೆ ಅದನ್ನು ಹೇಗಾಗಿ ಇಲ್ಲ.